काय नमः ॐ विघ्नराजाय नमः ॐ गौरीपुत्राय नमः ॐ गणेश्वराय नमः स्कन्दाग्रजाय नमः ॐ अव्ययाय नमः ॐ पूताय नमः ॐ दक्षाय नमः ॐ अध्यक्षाय नमः ॐ द्विजप्रियाय नमः ॐ अग्निगर्भच्छिदे नमः ॐ इन्द्रश्रीप्रधाय नमः ॐ वाणीप्रधाय नमः अव्ययाय नमः ॐ सर्वसिद्धिप्रधाय नमः ॐ सर्वतनयाय नमः ॐ र्वरीप्रियाय नमः ॐ सर्वात्मकाय नमः ॐ सृष्टिकर्त्रे नमः ॐ देवाय नमः ॐ अनेकार्चिदाय नमः ॐ शिवाय नमः ॐ शाय नमः ॐ बुद्धिप्रियाय नमः ॐ शान्धाय नमः ॐ ब्रह्मचारिणे नमः ॐ गजाननाय नमः द्वैमातुराय नमः ॐ मुनिस्तुत्याय नमः ॐ भक्तविघ्नविनाशनाय नमः ॐ एकदन्धाय नमः ॐ चतुर्बाहवे नमः ॐ चतुराय नमः ॐ शक्तिसंयुताय नमः ॐ लम्भोधराय नमः ॐ शुष्पकर्णाय नमः ॐ हरे नमः ॐ ब्रह्मविदुत्तमाय नमः ॐ कालाय नमः ॐ गृहपतये नमः कामिने नमः ॐ सुसोमसूर्याग्निलोचनाय नमः ॐ पाशाङ्कुशधराय नमः ॐ चण्डाय नमः गुणातीताय नमः ॐ निरञ्जनाय नमः ॐ अघल्मषाय नमः ॐ तुष्टाय नमः ॐ प्रसन्नात्मने नमः ॐ सर्वसिद्धिप्रदायकाय नमः ॐ विनायकाय नमः ॐ विघ्नराजाय नमः ॐ गौरीपुत्राय नमः ॐ गणेश्वराय नमः ॐ स्कन्दाग्रजाय नमः ॐ अव्ययाय नमः ॐ पूताय नमः ॐ दक्षाय नमः ॐ अध्यक्षाय नमः ॐ द्विजप्रियाय नमः ॐ अग्निगर्भच्छिदे नमः ॐ इन्द्रश्रीप्रधाय नमः ॐ वाणीप्रधाय नमः ॐ अव्ययाय नमः ॐ सर्वसिप्रधाय नमः ॐ सर्वतनेयाय नमः <usion> ॐ शर्वरीप्रियाय नमः ॐ सर्वात्मकाय नमः ॐ सृष्टिकर्त्रे नमः ॐ देवाय नमः ॐ अनेकार्चिताय नमः ॐ शिवाय नमः ॐ शुद्धाय नमः ॐ बुद्धिप्रियाय नमः ॐ शान्धाय नमः ॐ ब्रह्मचारिणी नमः ॐ गजाननाय नमः ॐ द्वैमातुराय नमः ॐ मुनिस्तुत्याय नमः ॐ भक्तविघ्नविनाशनाय नमः ॐ एकदन्धाय नमः ॐ चतुर्बाहवे नमः चतुराय नमः शक्तिसंयुधाय नमः ॐ लम्भोधराय नमः ॐ शुष्पकर्णाय नमः ॐ हरये नमः ॐ ब्रह्मविदुत्तमाय नमः ॐ कालाय नमः गृहपतये नमः कामिने नमः सु सोमसूर्याग्निलोचनाय नमः पाशाङ्कुशधराय नमः छण्डाय नमः ॐ गुणातीताय नमः निरञ्जनाय नमः अगल्मषाय नमः तुष्टाय नमः प्रसन्नात्मने नमः ॐ सर्वसिद्धिप्रदायकाय नमः